ह्यः निजन्त प्रयोगविषये एक सामान्य परिचयं प्राप्तवन्तः। अद्य विषयद्वयम्, एकं तु यदा लेखनं कुर्मः लेखनसन्दर्भे सन्देहः आगच्छति, यदा वयं पाठयामः वर्गेषु छात्राः तया दृष्ट्या प्रश्नान् पृच्छन्ति, यदा विशिष्य विभक्तिरूपाणि वयं वदामः तदा छात्राः पृच्छन्ति, देवेन इति वदति, रामेण इति वदति, कुत्र तवर्गनकारः अस्ति, कुत्र टवर्गनकारः अस्ति, तर्हि कथं वयं जानीमः कुत्र तवर्गनकारः लेखनीयः, कुत्र टवर्गनकारः लेखनीयः इति सामान्यं पठनकाले अस्माकं संशयः भवति, पाठनकाले छात्राणां संशयः भवति। अतः संशयनिवारणम् अस्माकं कर्तव्यमस्ति। तया दृष्ट्या वयं मुख्यभूतसूत्रसहितं, किन्तु यदा वयं वर्गेषु पाठयामः सूत्रसहितं न, किन्तु कारणं वयं पूर्वं पठितवन्तः, अस्माकं परिचयः अस्ति इति कारणेन सूत्रं स्मृत्वा किमर्थम् इति सूत्रं किं वदति, किमर्थं वयं परिवर्तनं कुर्मः इति। किन्तु यदा वर्गेषु पाठयामः, पत्राचारवर्गे पाठयामः, सूत्रस्य सारं पाठयामः पर्याप्तं, सूत्रं पाठनीयम् इति नास्ति। अतः अद्य प्रथमः अंशः अस्ति णत्वम् इति। पूर्वं ह्यः निजन्तविषये उक्तवान् किल, तस्मिन्नेव पुस्तके पूर्वमस्ति णत्वम्, अतः णत्वनिजन्तमित्येव पुस्तकस्य नाम अस्ति। अतः णत्वविषये वयं किञ्चित् पश्यामः। णत्वं नाम नकारः, नकारः टवर्गनकारः कुत्र भवति, तस्मिन् विषये वयं पश्यामः। तत्र एकं सूत्रं, पाणिनीयं सूत्रमस्ति, रषाभ्यां नो णः समानपदे इति एकं प्रधानं सूत्रमस्ति। रषाभ्यां नो, रषाभ्यां नो णः समानपदे इति अस्ति। एकवारं सूत्रं वदामः, रषाभ्यां नो णः समानपदे। यदा णः अनन्तरं समानस अस्ति, किं कुर्मः, नः समानपदे, एकः सकारः, इतः ततः किं वदामः, इतस्ततः वदामः किल, अतः विसर्गानन्तरं त अस्ति, इस् आगच्छति, विसर्गानन्तरं स अस्ति, इस् आगच्छति, अतः उच्चारणसमये नः समानपदे इति वदामः। इदानीं सूत्रं, इदानीं सूत्रं पठितवन्तः, सूत्रार्थः कः इति पश्यामः। प्रथमं यदा वयं श्लोकं पाठयामः किं वदामः, प्रथमसोपानं किं, पदच्छेदः, समानक्रमः अत्र, कारणं पाणिनी किं करोति इति चेत् सूत्रेषु अपि सन्धिप्रयोगं कृत्वा एव करोति, अतः सूत्रम् इदानीं पठितवन्तः, तत्र सूत्रस्य अर्थ अवगमनात् प्राक् पदविभागः करणीयः, तदा एव सूत्रस्य अर्थं ज्ञातुं वयं शक्नुमः। तदर्थमेव श्लोकपठनसन्दर्भेपि श्लोक अर्थ अवगमनार्थं प्रथमसोपानमस्ति सन्धिच्छेदः, पदविभागः इति। अतः अत्रापि समानम्। इदानीं रषाभ्यां नो इति अस्ति, नः नः नः
समानपदे अतः नो इति तत्र किं भवति नः रसाभ्यां नः नः समानपदे नो इति यदा अस्ति अस्माकं संशयः नो नः नः इति अस्ति तदा एव किञ्चित् संशयस्य आरम्भः जातः नाम अत्र नो तत्र नः इति यदा विभजनं करोति न नाम नकारः तत्र षष्ठी विभक्तिः अस्ति नो तत्र नः इति नस्य इति अर्थः नस्य रसाभ्यां इति अस्ति तत्र र इति रेफः रकारः इति वदामः ष इति चेत् षकारः रेफ षकार सामान्यं यद् वदति तद् आचरति महर्षिः किल अतः पाणिनी महर्षिः अस्ति सः किं करोति व्याकरणसूत्रं यद् वदति तस्य सूत्रे तस्य क्रियान्वयनं करोति प्रयोगं कृत्वा प्रदर्शयति अतः अत्र समस्तपदमस्ति रसाभ्याम् इति र इति अस्ति श तत्र समासविषये किञ्चित् परिचयः अस्ति वा तत्र प्रधानतया समासचतुष्टयं वदामः तत्पुरुषसमासः तत्पुरुषसमासस्य अन्तर्गतः एव कर्मधारः अनन्तरम् अव्ययीभावसमासः द्वन्द्वसमासः बहुव्रीहिसमासः इति प्रधानतया वयं समासचतुष्टयं तत्र अन्तर्गतभेदाः सन्ति तत्यजत् तत्र द्वन्द्वसमासः इति एकः समासः अस्ति द्वन्द्वसमासः द्वन्द्वं नाम किं द्वयम् इत्यर्थः द्वन्द्वयुद्धम् इति वदन्ति किल नाम द्वयोर्मध्ये युद्धं चलति द्वन्द्वम् इति अनन्तरम् अस्माकं मनसि अपि द्वन्द्वं भवति गच्छामि वा न वा पठामि वा न वा पाठयामि वा न वा एवं द्वन्द्वमागच्छति तत् द्वन्द्वम् अत्र द्वन्द्वसमासः इति पदद्वयं वयं योजयित्वा वदामः अत्र र इति अस्ति रकारः षकारः रकारश्च षकारश्च तत्र रकार इति स्थाने र रश्च षकार इति स्थाने षश्च रश्च षश्च रसौ इति भवति रामौ इति वदामः रामश्च रामश्च रामौ एवं रः च षः च रः नाम रेफः इत्यर्थः ष इति षकारः इत्यर्थः यदा द्वयं योजयति द्वन्द्वसमासं करोति रसौ इति भवति इदानीं रामाभ्यां कुत्र कुत्र आगच्छति रामाभ्यां एकवचने आगच्छति वा द्विवचने आगच्छति वा बहुवचने आगच्छति वा द्विवचने आगच्छति कुत्र कुत्र आगच्छति तृतीया चतुर्थी पञ्चमी रामाभ्यां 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 इति सामान्यं वयं वदामः संस्कृते द्विवचनमस्ति तदेव कष्टमिति अत्यन्तसरलं द्विवचनं सामान्यं वयं वर्गेषु वदामः स्मरणार्थं यदा यूनिवर्सिटि गच्छति इदानीम् अग्रे पठितुम् इच्छति तदा ते एलिजिबिलिटि अस्ति वा इति परिशीलयन्ति तदा इदानीम् एकः बि ए योजयितुम् इच्छति तदा टेन्त् पास् अभवत् वा प्लस् टु प्लस् पास् अभवत् वा इति पश्यति अनन्तरमेव तस्य अङ्गीकारः इदानीम् एकः पि जि एम् ए पठितुम् इच्छति एम् ए संस्कृतं पठितुम् इच्छति तदा किं करोति
प्रथमं दश समाप्तं, प्लस् टु समाप्तं वा, अनन्तरं डिग्रि वर्षत्रयं कृतवान्, एकवर्ष डिग्रि वा वर्षत्रयं कृतवान् वा, अनन्तरमेव तस्य अग्रे अनुमतिः। एवमेव यूनिवर्सिटि विश्वविद्यालयस्य नियमः इव अस्ति एकः नियमः इति चेत् इदानीं प्लस् टु, अतः प्रथमा विभक्ति द्वितीया विभक्ति समानरूपं रामौ रामौ, अनन्तरं डिग्री वर्षत्रयम्, अतः रामाभ्यां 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 पोस्ट् ग्राजुवेट् वर्षत्रयं रामयोः रामयोः टु प्लस् त्री प्लस् टु, एतत् स्मरामः चेत् पर्याप्तम्। तत्र पुल्लिङ्गे समानं स्त्रीलिङ्गे समानं नपुंसकलिङ्गे अपि समानम्, अतः अत्यन्तसरल उपायः अस्ति, अतः द्विवचने क्लेशः इति न। तत्र अत्यन्तसरलं रूपं किम् इति चेत् द्विवचनरूपम् एव, तत् स्मर, अतः अत्र रसाभ्याम् इति अस्ति। कुत्र क्लेशः भवति इति चेत् का विभक्तिः, तृतीया वा चतुर्थी वा पञ्चमी वा यदा भवति तदा एव क्लेशः। कथं क्लेशनिवारणं कुर्मः इति चेत् तस्य अर्थः कः, वाक्ये यदा पश्यामः तद् अनुसृत्य एव तद्भवति। केवलं संस्कृते एव इति न, समानपदं भवति किन्तु तस्य अर्थः भिन्नः भवति। एकं तु स्पेल्लिङ्ग् भिन्नं भवति, उच्चारणं समानं भवति, रेड् इति अस्ति, केवलम् अहं रेड् इति वदामि, तस्य अर्थः कः इति यदा पृच्छामि किं वदन्ति, तदा प्रश्नं पृच्छन्ति, भवान् वर्णविषये वदति वा क्रियाविषये वदति वा, कारणम् उच्चारणसन्दर्भे किं समान उच्चारणम्, समान स्पेल्लिङ्ग् अपि अस्ति, उच्चारणभेदः अपि नास्ति कुत्रचित्, कुत्रचित् किं भवति समान स्पेल्लिङ्ग् भवति, उच्चारणभेदः भवति, रीड् रेड् तत्र तत्र स्पेल्लिङ्ग् भिन्नमस्ति वा, समानं, किन्तु एकत्र रीड् इति वदति अन्यत्र रेड् इति वदति, अतः भाषासु एतादृशक्लेशाः भवन्ति। क्लेशनिवारणं कदा भवति, तस्य अर्थः कः इति किञ्चित् अवगच्छामः, सन्दर्भम् अवगच्छामः, क्लेशनिवारणम् अत्र रसाभ्याम् इति पञ्चम्यां कृतवान् अस्ति। तद् कथं वयं जानीमः, सामान्यं यदा पाणिनिसूत्रं पठामः तु सूत्र अवगमनार्थं परिभाषासूत्रम् इति एकमस्ति, संज्ञासूत्रम् इति एकमस्ति, परिभाषासूत्रम् इति एकमस्ति। संज्ञा किं करोति, तस्य नाम किं, तर्हि इत् इति संज्ञा, इत् इति एकं नामकरणम् अस्ति, तद् इत् संज्ञा इति वदामः। अत्र परिभाषासूत्रं कुत्र इति चेत् अहम् एवं वदामि कथम् अवगन्तव्यम्, सूत्रे एवमस्ति कथम् अवगन्तव्यं, तदर्थम् एकम् उदाहरणं वदामि। वयं सन्धिं पठामः, ण्सन्धिः इति अस्ति, तत्र एकं सूत्रमस्ति इको यणचि इति सूत्रमस्ति, इको यणचि पदविभागं करोतु, इति अस्ति इकः यण् अचि, इकः नाम इक् इति प्रत्याहारः, तत्र कानि अक्षराणि भवन्ति, यण् इति प्रत्याहारः, तत्र यावरल हयवरट् आगच्छति किल, तत्र हा विहाय यावरल इति आगच्छति, तर्हि इक् इत्युक्ते किम् इति वयं जानीमः, यण् इत्युक्ते वयं जानीमः, इदानीम् इक् स्थाने यण् आगच्छति वा, यण् स्थाने इक् आगच्छति वा, तत्र परे इति नास्ति किल,
पूर्वं पठितवती अतः परे इति वदति परं वदति पठितात् परं वदति किन्तु सूत्रे परम् इति नास्ति अतः सः वदति तस्मिन् इति निर्दिष्टे पूर्वस्य तस्मिन् इति सप्तमी विभक्ति सूत्रे सप्तमी विभक्ति यदा अहं प्रयोगं करोमि तदा यत्र परिवर्तनम् अस्ति इति वदामि तत् परिवर्तनं कुत्र भवति पूर्वम् अचि इति सप्तमी अतः यत् परिवर्तनं भवति यत्र परिवर्तनम् अस्ति तदनन्तरं सप्तमी भवति अतः सप्तमी पूर्वं यदस्ति तत्र एव परिवर्तनं भवति एवं तद् परिभाषासूत्रं तस्मिन् निर्दिष्टे पूर्वस्य इति अतः कुत्र परिवर्तनं भवति यण् आगच्छति कुत्र आगच्छति अच् परमस्ति तद् पूर्वम् एव यण् आगच्छति इति अनन्तरं कुत्र आगच्छति इति वक्तुं षष्ठी यदा निर्देशं करोति तस्मिन् स्थाने अतः इकस्थाने इति वदामः सूत्रे षष्ठी विभक्तिप्रयोगं करोति चेत् तस्मिन् स्थाने इति स्वीकरणीयम् अतः एव इकः स्थाने ई ऊरु स्थाने यावादालागच्छति अचि परे अनन्तरं किम् अस्ति अच्चक्षरम् अस्ति अतः तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रम् इको ज्ञात्वा एव वयम् इको यनचि इति सूत्रम् अवगन्तुं शक्नुमः अनन्तरं तस्मादिति उत्तरस्य तस्मात् इति का विभक्तिः पञ्चमी विभक्तिः पञ्चमी विभक्ति पञ्चमी विभक्ति सूत्रे अहं प्रयोगं करोमि चेत् पञ्चमी विभक्तिप्रयोगं करोमि चेत् परिवर्तनं तस्मात् अनन्तरं यदस्ति तत्र परिवर्तनम् इत्यर्थः अतः अत्र रसाभ्यामिति पञ्चमी अस्ति अतः रकारात् परं षकारात् परं कः कीदृशपरिवर्तनमस्ति रेफात् परं नकारः अस्ति षकारात् परं नकारः अस्ति सः नकारः किं भवति णकारः भवति णः नाम नकारस्य तवर्गनकारस्य णः भवति नाम तवर्गनकारः भवति अतः रसाभ्या इति तत्र पञ्चमी विभक्तिः अस्ति अतः रात् परस्य नकारस्य इति अर्थः स्वीकरणीयः रेफात् परस्य नकारस्य नकारः भवति षकारात् परस्य नस्य नकारः भवति इत्यर्थः र ष पञ्चमी इति कारणेन पृथक् करोति चेत् रात् नाम रकारात् रेफात् ष नाम षकारः षकारात् परम् अस्ति किमस्ति नकारः अस्ति अतः अत्र पञ्चमी अस्ति रसाभ्यां नो नाम षष्टि तत्र नकारस्य स्थाने एव परिवर्तनम् आगच्छति अतः न तवर्गनकारः अस्ति तवर्गनकारस्य स्थाने तवर्गनकारः आगच्छति कदा आगच्छति पुनः तस्य नियमं वदति समानपदे इति वदति समानपदे वयं समस्तपदं तदेव समानं समस्तपदम् इति समासः इति वदामः किल समस्तपदं नास्ति चेत् असमस्तपदम् तद् अन्यपदेन व्यवहारं कर्तुं शक्नुमः अखण्डं पदं सखण्डं पदम् इति वदामः अखण्डं पदं नाम तत्र समासः नास्ति पृथक् पदम् इत्यर्थः सखण्डं पदं नाम तत्र सहितमस्ति खण्डसहितमस्ति अन्येन पदेन सह अस्ति नाम समस्तपदम् इति इदानीं रामः इति वदामि सखण्डं वा अखण्डं वा अखण्डं पदं शिवः कृष्णः अखण्डं पदम् इति गृहनाम
सखण्डं गृहे इति एकपदमस्ति नाम योजयित्वा समस्तपदं गृहनाम इति वदामः अतः द्विविधमस्ति सखण्डं पदम् इति अस्ति अखण्डं पदम् इति अस्ति समानपदे नाम अखण्डे पदे असमस्तपदे इत्यर्थः समस्तपदेन यं नियमम् अहं वदामि सः नियमः कुत्र साध्यः भवति असमस्तपदे अखण्डे पदे समस्तपदे न अतः समानपदे इति सः वदति इदानीं रसाभ्याम् इति पदस्य अर्थं वयं जानीमः रेफात् परं परस्य अनन्तरं रेषकारात् परस्य इति अर्थः नः इति चेत् नकारस्य इति अर्थः अनन्तरं का तत् परिवर्तनं किम् अस्ति नः न नकारः आगच्छति टवर्गनकारः आगच्छति कदा आगच्छति नियमः कः समानपदे समानपदे इत्युक्ते कः अर्थः समस्तपदं नास्ति अतः असमस्तपदे तद् अन्य इतोपि सुलभतया चेत् अखण्डे पदे सखण्डे पदेन अखण्डे पदे अखण्डे पदे रयखाद् परस्य नकारस्य णकारः भवति षकारात् परस्य नकारस्य णकारः भवति इति अर्थः समानपदे इत्युक्ते समस्तपदे इति कुत्रापि लिखितमस्ति वा समानपदे तस्य एवं समस्तपदम् इति पारिभाषिकरूपेण लिखितमस्ति वा अस्माभिः अत्र र इति अस्ति किल तत्र एव ऋकारः अपि अस्ति अतः ऋकारात् परस्य नकारस्य रेफात् परस्य नकारस्य षकारात् परस्य नकारस्य णत्वं भवति इति सूत्रस्य अर्थः अवगन्तव्यः इदानीम् अक्षरत्रयं ऋ ऋकारात् परस्य तत्र ऋ र इति अस्ति किल रेपः द्वयमपि योजय सूचयति एकं तु ऋ इति अपि सूचयति अनन्तरं र इत्यपि रेपस्य अपि सूचना अस्ति अतः ऋकारात् परस्य नकारस्य रेफात् परस्य नकारस्य अनन्तरं षकारात् परस्य नकारस्य किं भवति णत्वं भवति कदा असमस्तपदे अखण्डे पदे सूत्राणि उदाहरणानि पश्यामः सरलं भवति इदानीं यदा शब्दं वयं लिखामः करः इति वदामः तृतीया करः करौ कराः करं करौ करान् तावत्पर्यन्तम् अस्माकं संशयः अभूत् यदा तृतीया एकवचनम् अस्ति तदा करेण वा करेण वा इति संशयः आगच्छति इदानीं तस्य उत्तरं भवन्तः एव नत्वमस्ति वा नास्ति वा केन कारणेन नकार नत्वम् आगच्छति रेफात् परस्य नकारस्य प्रथमं किं कुर्मः सामान्यं देवशब्दं पठित्वा तदेव वयं लिखामः देवेन एव करेन इति लिखामः अनन्तरं सूत्रं पठितवन्तः सूत्रस्य प्रयोगः कर्तव्यः तदा किं कुर्मः रेपः अस्ति नकारः अस्ति रेफात् परस्य नकारस्य नत्वं भवति इति पाणिनिः आज्ञां दत्तवान् अस्ति अतः पाणिनेः आज्ञानुसारं वयं किं कुर्मः नत्वं तत्र योजयामः अतः करेण नरः नरेण एव रेपः तृणम् इति वदामः लणिकर इति शब्दः समस्तपदं वा असमस्तं पदं वा सखण्डं वा अखण्डं वा अखण्डं पदम् अतः नियमानुसारम् अखण्डं पदमस्ति कर अनन्तरं नकारः आगच्छति करे न इति
अतः रेफात् परं नकारः अस्ति अतः तस्य नकारस्य णत्वं भवति अतः पूर् अत्र अर्थः समानपदे इति चेत् अन्यपदं नास्ति एकमेव पदमस्ति इत्यर्थः अतः सूत्रस्य अर्थः पूर्णतया तत्र अन्वयं प्राप्नोति अतः करेण इति नकारस्य परिवर्तनं कुर्मः भवती अग्रे अग्रे गच्छ प्रथमसोपानं प्रथमसोपानं कृत्वा गच्छ इदानीं कुत्र परिवर्तनमस्ति इत्येव वयं चर्चां कुर्मः किल तत्र इन्नित्यवयं तत्र संशयः एव नागच्छति अस्माकं कुत्र संशयः आगच्छति एकं तु तृतीय एकवचने आगच्छति अथवा षष्टि बहुवचने आगच्छति अतः कुत्र परिवर्तनं कुत्र क्लेशः अस्ति तस्य एव समाधानम् आवश्यकम् यदा ज्वरः एव नास्ति वैद्यचिकित्सालयं गच्छति वा न गच्छामः यदा ज्वरः अस्ति तदा एव वयं वैद्यं द्रष्टुं गच्छामः अतः चिकित्सा कदा आवश्यकी भवति यत्र संशयः आगच्छति तत्र चिकित्सार्थं पाणिनी किं कृतवान् अस्ति मार्गदर्शनं कृतवान् अस्ति अतः तद् अवलम्ब्य वयं गच्छामः अतः इदानीं र आगच्छति तृणम् इति वदामः तृ न इदानीं तत्र णत्वं भवति वा न वा किमर्थं णत्वम् अस्ति अतः नकारस्य परिवर्तनं रेफात् परस्य नकारस्य णत्वं भवति समानपदे अतः केवलं णत्वं भवति इति वदामः आरम्भस्तरे अस्माकं स्पष्टता न भवति अतः सूत्रानुसारम् अस्माभिः किं करणीयम् रेफात् परस्य नकारस्य णत्वं समानपदे तदा किं भवति स्पष्टं भवति अनन्तरं सहजतया तस्य परिवर्तनं अतः आरम्भस्तरे यदा वयम् अभ्यासं कुर्मः एवम् उक्त्वा अभ्यासं कुर्मः मेष मेषः इति वदामः किल तृतीया एकवचने किम् आगच्छति प्रथमं सहजतया सवर्गणकारं लिखामः मेषेन इति अनन्तरं सूत्रं पश्यामः न वा न वा इति तदा षकारात् परस्य नकारस्य णत्वं भवति समानपदे समस्तपदेन समानपदे तदर्थमेव न सखण्डे पदे अखण्डे पदे अखण्डे पदे अतः मेषेण इति भवति एवमेव षष्ठी मध्ये अपि अतः नकारः कुत्र आगच्छति इति पश्यामः चेत् परिवर्तनं तृतीया एकवचने तृतीया विभक्ति एकवचने षष्ठी बहुवचने अतः जागरूकतया वयं तत्र श्रद्धां दद्मः चेत् तत्र अक्षरदोषः न सम्भवति एतत् प्रथमसोपानं अतः प्रथमसोपाने ऋकारात् परस्य नकारस्य णत्वं भवति अखण्डे पदे रेफात् परस्य नकारस्य णत्वं भवति अखण्डे पदे षकारात् परस्य नस्य णत्वं भवति अखण्डे पदे एतद् स्पष्टम् इदानीं द्वितीयं सोपानमस्ति रामेण इति वयं लिखामः किन्तु रषाभ्यां नूनः समानपदे इत्येव वयं पठितवन्तः किन्तु तत्र किमस्ति र अनन्तरं नकारः नास्ति मकारः एव अस्ति किल र अनन्तरं मकारः अस्ति किल तर्हि परिवर्तनम् अस्ति वा नास्ति वा किमर्थं न इति कुर्मः सामान्यपुस्तकेषु कदाचित् अस्माकं मनसि एतद् भवति प्रिण्टिङ्ग् मिस्टेक् वा इति मुद्रणदोषः वा इति भवति मुद्रणदोषः न तत्र नियमः अस्ति अन्य एकं सूत्रमस्ति इदानीं पूर्वसूत्रमत्र अस्ति तत्र रकार रेफात् अग्रिम अक्षरं
किमस्ति नकारः शकार अनन्तर अक्षरं नकारः ऋकार अनन्तर अक्षरं नकारः अव्यवधानम् इति वदामः नाम मध्ये अन्य अक्षरं नास्ति मध्ये अन्य अक्षरं नास्ति किन्तु यदि व्यवधानं भवति राम इति अस्ति तृतीया मध्ये किं भवति रामे न इति कवर्गनकारं प्रथमं स्वीकुर्मः इदानीं रेफनकारयोर्मध्ये अन्य अक्षरमस्ति मकारः अस्ति एवम् अस्ति चेत् कदा परिवर्तनं भवति तदा पाणिनी वदति इदानीम् इर् इत्येव कर्ण इति वदामः इर् न अस्ति नकारः कर्णः इति वदामः किन्तु तत्र अच् सहितम् अस्ति रारारीरीरुरु सर्वं भवति शाशाशीषि अच् सहितं भवति तदापि परिवर्तनं भवति इदानीं मेषेण इति उक्तवान् कृष्ण इति पश्यतु कृ इष् अनन्तरं न अस्ति इष् अनन्तर अक्षरं नकारः परिवर्तनमस्ति किन्तु मेषेण कृष्णपर्यन्तमेव अन्यत् न कृष्ण तत्र इष अनन्तरं नकारः परिवर्तनमस्ति नत्वम् आगच्छति मेषेण करेण तत्र केवलं इर् न तत्र अच् सहितम् अस्ति रे करेण मेषेण इति अच् सहितम् एकारसहितम् अस्ति तदापि परिवर्तनं भवति तदेव अट् इति वदति अट् इति प्रत्याहारः अस्ति अट् नाम किम् एकवारम् आगेशसूत्रं जानीमः वा एकवारं वदामः वा अतः अतः इच् पर्यन्तं पश्यामः सम्पूर्ण स्वराक्षराणि भवन्ति अनन्तरं ह य व र किल अतः अट् तत्र किम् अस्ति अच् अनन्तरं हट् अच् हट् योजयति चेत् अट् भवति अतः इदानीं प्रथमम् एकं स्वीकुर्मः अच् पर्यन्तं स्वीकुर्मः नाम रेफः अस्ति शकारः अस्ति अच् सहितमस्ति तदा परिवर्तनं भवति नाम रारारीरीरुरु इति अस्ति तत्रापि परिवर्तनं भवति शाशाशीशीषुषु इति शकारः अच् सहितमस्ति तत्रापि परिवर्तनं भवति इत्यर्थः अनन्तरम् अन्य नियमं वदति अन्यं वदति तत्र कानिचन अक्षराणि वदति एतेषां योगे प्रयोगे परिवर्तनं भवति तत्र कुप्वाङ्नुम् इति अस्ति कु नाम कवर्गः इत्यर्थः क कवर्गः इति वक्तुं पाणिनि किं करोति ऊ इति इत् योजयति उदित् इति वदामः उकारं तत्र इत् उकारं न योजयामः तद् उकारं किं सूचयति सम्पूर्णवर्गः इति इदानीं कु इति चेत् कवर्गः चु इति चेत् चुवर्गः वा चवर्गः टु इति चेत् कवर्गः तु इति चेत् कवर्गः पू इति चेत् मू इति चेत् मू इति न पवर्गः इति न पवर्ग एव आगच्छति तत्र वर्गः सम्पूर्णवर्गः इति वक्तुं पाणिनि किं करोति एक उ योजयति उदित् इति वदामः कु चु टु तु पु सर्व उदित् इति वदति अतः अत्र कु इति अस्ति नाम कवर्गः इत्यर्थः पुवाङ् इति अस्ति सन्धि तत्र पु आङ् पु आङ् तदा किं भवति कः सन्धिः भवति ऊ अस्ति अ अस्ति इको एनर्जि पठितवन्तः किल एण् सन्धिः आगच्छति अतः पु आङ् क्वाङ् इति अस्ति तत् सर्वं पठित्वा एव चैनीजनाः चीनजनाः नामकरणं कुर्वन्ति अतः अत्र पू नाम पवर्गः
आम् इति अस्ति नुम् इति अस्ति तस्य प्रयोगः बहु विरलः अतः इदानीं तात्कालिकं तत् त्यजामः एतत् त्रयं स्वीकुर्मः कु नाम कवर्गः पू नाम पवर्गः अनन्तरम् अच् हट् अच् पूर्वम् उक्तवन्तः इदानीं हट् नाम हयवर एतत् तत्र रेफः पूर्वमेव रषाभ्याम् इति सूचितवान् तत् त्यजतु इदानीं त्रयोदश अक्षराणि कवर्ग पवर्ग यावाः त्रयोदश अक्षरेषु एकं वा द्वयं वा त्रयोदश अक्षराणि वा रेफनकारयोर्मध्ये षकारणकारयोर्मध्ये ऋकारणकारयोर्मध्ये आगच्छति अथवा आगच्छन्ति तदा तत्त्वं भवति इत्यर्थः अतः अस्माकम् हस्ते एक चेक् लिस्ट् अस्ति अतः णत्वपरिवर्तनं यदि करोति एकवारं चेक् लिस्ट् परिशील्य नकारः परिवर्तनं करणीयम् अतः एतानि अक्षराणि विहाय यदि अन्य अक्षराणि आगच्छन्ति तर्हि कः अर्थः न भवति अतः एव इदानीं रामेण तत्र रा इति अस्ति अनन्तरम् अनुक्षणं नकारः न अनन्तरमेव नकारः मध्ये मा इति अस्ति किमर्थं नत्वम् आगच्छति रेफनकारयोर्मध्ये पवर्गः अस्ति अतः नत्वम् आगच्छति रामेण इति वदामः देवेन तत्र नत्वं किमर्थं नागच्छति रेफः एव नास्ति ऋकारः नास्ति षकारः नास्ति अतः तत्र परिवर्तनमेव नास्ति मेषेण तत्र किमर्थं परिवर्तनं केवलं षकारः इति न वक्तव्यः षकारात् परस्य नकारस्य नत्वम् अखण्डे केवल कारणं श यत्र यत्र श अस्ति तत्र तत्र परिवर्तनमस्ति वा कुत्र अस्ति तत् किम् अत्सहितम् अस्ति अतः रषाभ्यां नोनः समानपदे इति अस्ति अट्टति तत्र योजनीयम् अतः इदानीं सोपानत्रयं कुर्मः प्रथमसोपानं ऋकारात् अनन्तरं नकारः भवति रेफात् अनन्तर अक्षरं नकारः अस्ति षकारात् परं नकारः अस्ति तदा नत्वं भवति अखण्डे पदे इति स्टाण्डर्ड् स्मरणं द्वितीयं सोपानं केवलम् इर् इश् इति न अच् सहितं भवति तदापि परिवर्तनं भवति तत्र करेण मेषेण इति उक्तवन्तः तृतीयं सोपानं ऋकारनकारयोर्मध्ये कवर्गः पवर्गः यावाः एतेषु अक्षरेषु एकं वा द्वयं वा अथवा एतानि अक्षराणि आगच्छन्ति अथवा एतन्मध्ये विद्यमानम् एकम् अक्षरम् आगच्छति तदा परिवर्तनं भवति यदि अन्य अक्षरम् आगच्छति तदा परिवर्तनं न भवति स्पष्टम् एवं सोपानत्रयम् इदानीं निश्चयेन नकारात् पूर्वं विकारः भवेत् नो चेत् षकारः भवेत् नो चेत् रेफः भवेत् कुत्रचित् द्वयं भवति इदानीं कृष्णे कृष्ण इति अस्ति ऋ अपि अस्ति इष अपि अस्ति किन्तु समीपे किमस्ति इष अस्ति अतः वयं न इति कुर्मः तदेव केवलं नकारः अस्ति परिवर्तनम् इति न नकारस्य परिवर्तनस्य नियमः अस्ति तत् पूर्वं ऋकारः वा रेफः वा षकारः वा तद् परिशील्य अनन्तरम् एवं सूत्रद्वयं रषाभ्यां नो नः समानपदे व्यवायेपि व्यवायः नाम मध्ये इत्यर्थः अव्यवधानं व्यवधानम् इति उक्तवान् किल पूर्वं पार्श्वे एव अस्ति अग्रिमाक्षरमेव अस्ति किन्तु अत्र रामेण इति वदामः अग्रिमाक्षरं न
मध्ये अन्य अक्षरम एवं तदेव व्यवायेपि मध्ये आगच्छति तः इति अर्थः अनन्तरम् एक पूर्वं भगिनी उक्तवती रामान् देवान् तत्र इन् अस्ति किल इति तत्र सः वदति पदान्तस्य पदान्ते अस्ति यद्यपि नियमाः सन्ति किन्तु पदान्ते यदा भवति तत्र न नाम इन् इति अन्तिमाक्षरं भवति तत्र परिवर्तनं नत्वं न भवति अतः एव वयं पुल्लिङ्गे शब्देषु पश्यामः द्वितीया बहुवचने इन् इत्येव भवति हरीन् हरिणा इति परिवर्तनमस्ति हरीन् इति अस्ति गुरुणा इति अस्ति गुरून् रामः रामेण रामान् अतः पदान्तस्य इति सूत्रमस्ति नाम पदान्ते यदा नकारः अस्ति तस्य नकारस्य परिवर्तनं नास्ति नत्वं न भवति नाम इन् इत्येव भवति अतः छात्रान् यदा वदामः कुत्र परिवर्तनमस्ति इति वदामः कुत्र परिवर्तनं नास्ति परिवर्तनं द्वितीया विभक्ति बहुवचने यद्यपि नियमानुसारं अक्षराणि तत्र सन्ति तथापि द्वितीया विभक्ति बहुवचने परिवर्तनं नास्ति इन् एव भवति अनन्तरं कुत्र परिवर्तनमिति वयं दृष्टवन्तः अत्र संशयः अस्ति वा नामपदे इति स्वीकर्तुं शक्यते किल इतोपि सरलतया वक्तव्यं चेत् नामपदे एतत् समानपदे इति अस्ति किल तत्र वयं सर्वाणि नामपदानि तदेव किन्तु तत्र इदानीं गृहनाम इति तत्र द्वयमपि नामपदमेव किल अतः इदानीं रामायणम् इति वदामः रामायणं समस्तपदं वा असमस्तपदं वा अखण्डं पदं वा सखण्डं पदं अस्तु अखण्डं पदम् अस्तम् उपरि कुरु किं राम इति एकमस्ति अयम् इति एकमस्ति समासं कुर्मः रामायणं रामस्य गतिः नडैल् उयर्न्द नायकन् इति तदेव गतिः नाम नडै इत्यर्थः तस्य व्यवहारः तस्य आचारः अतः रामायणं तत्र कथं स्पेल्लिङ्ग् अस्ति नकारस्य परिवर्तनमस्ति वा नास्ति वा रामायणं नत्वमेव आगच्छति पाणिनी विरुद्धमस्ति न न सेकेण्ड् रूल् मध्ये अपि नास्ति किल न न इदानीं तत्र इदानीं पूर्वं यत् नियमम् उक्तवान् किल समानपदे इति समानपदं नास्ति किन्तु तत्र परिवर्तनं वयं कुर्मः अतः तत्र संज्ञायां नो नः इति संज्ञा यदा भवति तत्र यद्यपि समस्तपदमस्ति तथापि णः नकारस्य नकः भवति संज्ञा संज्ञायां नो नः नाम यदा संज्ञापदानि भवन्ति रामायणम् इति शूर्पणखा इति वदामः शूर्प नख इति पदद्वयं योजयित्वा एव वयं समस्तपदं कृत्वा एव शूर्प तदा शूर्पनखा वा नखा इति नत्वम् आगच्छति अतः संज्ञायाम् इति एकः नियमं वदति यदि संज्ञा भवति यद्यपि समस्तपदं भवति तत्र नकारस्य परिवर्तनं भवति इति अर्थः शरवणः यद्यपि पूर्वम् उक्तवन्तः समानपदे इति तत्र किम् असमस्तपदम् इति उक्तवन्तः अखण्डं पदम् इति उक्तवन्तः सखण्डे पदे अपि रामायण पदद्वयं समासम् एव कुर्मः तत्र सखण्डपदमेव पूर्वनियमानुसारम् अखण्डे पदे एव किल परिवर्तनम् किन्तु रामायण तत्र नत्वस्य परिवर्तनं कुर्मः नकार नत्वम् आगच्छति
तं सः किं वदति संज्ञापदानि यदा भवन्ति संज्ञापदानि समस्तपदे यदा आगच्छन्ति तत्र नत्वस्य प्रयोगः भवति इदानीं तात्कालिकं चिन्तयतु रामायण एकग्रन्थस्य नाम शूर्पणखः एकस्याः नाम तादृशमेव स्वीकरोतु तत्र यदा इतोपि गच्छामः भ्रमणं भवति भ्रमयति निजन्तम् अतः एवं नामानि भवन्ति अतः अधिकतया रामायणस्य पदस्य प्रयोगं कुर्मः तत्र नकारः आगच्छति यद्यपि समस्तपदमस्ति तथापि संज्ञापदं चेत् तत्र नकारः आगच्छति अतः उदाहरणद्वयं वयं स्वीकुर्मः एकं शूर्पणखः रामायणम् एतत् अन्यत्र न नाम इति चिन्ता तात्कालिकं यथा तत्र अन्तर्गच्छामः इतोपि गभीरता इदानीम् अतः यत्र यत्र समस्तपदमस्ति तत्र तत्र परिवर्तनमस्ति इति वा न विष्णुसहस्रामे एकमागच्छति सुरनरखगो भोगि गन्धर्वदैत्यैः इति आगच्छति किल सुरनर सुरनर इति नास्ति न एव अस्ति सुरनर समस्तपदे अस्ति किन्तु तत्र न नकारस्य परिवर्तनत्वं न आगच्छति तत्र संज्ञा नास्ति संज्ञा नास्ति इत्यर्थः सर्वत्र सुबन्धानां सुपासः एव सुबन्धानां मध्ये एव न न सामान्यं फिलासफि क्लास् मध्ये ते वदन्ति अजस्य कति पादाः सन्ति पादचतुष्टयमस्ति अजस्य पादचतुष्टयं पादचतुष्टयुक्तं सर्वम् अजे अजाः वा सर्वे अजाः वा ஆட்டுக்கு நாலு கால் நாலு கால் இருக்கிறதுலாம் ஆடு இல்லை அத்த விசேஷத்தையா தத்திர கிம் பவதி இது சேத் எவம் சம்யா இது சக நாமகரணம் கிருதவான் தாதிருஷ பிரயோகே எத்திபி சமாசே ஆகச்சதி தத்திர நத்வம் ஆகச்சதி கிந்து சர்வத்ர இதி நா அத்த சுர நர கககோ போகி கந்தர்வ தைத்யை தத்திர சுர நர தத்திர சம்யா நாஸ்தி किमर्थं तत्र परिवर्तनं नास्ति संज्ञा नास्ति इति स्मर्तं कारणं वयं कार्यानेन वयं लिखामः तत् कार्यानेन तदा नत्वं न भवति किल तत्र का इर् या न कारणं कार् इति भिन्नं यानम् इति भिन्नं सखण्डं सखण्डं पदं यानम् एवमेव किन्तु कार्याने कार्यानम् अतः सखण्डम् इति कारणेन यानम् इत्येव नकारः एव न कार् इति योजितवती किल तदपि तद् विखण्डं पदं विदेशीयपदं तत्र अस्माकं सूत्रस्य प्रवृत्तिः तत्र द्वयमपि अस्ति कापि भाषा भवतु तमिळ् इदानीम् अस्माकं व्यवहारभाषा अस्ति वयं सम्यक् तमिळ् मध्ये वदामः तेन कारणेन तमिळ् अत्यन्तं सरलम् इत्यर्थः वा अतः तमिळ् कठिनम् इति निश्चयं कुर्मः वा न स्तरभेदः अस्ति यदा लिट्रेचर् पठति तत्र काठिन्यमपि भवति सामान्य तत्रापि इदानीं सम्भाषणं कुर्मः कठिनमस्ति चेत् कथं सम्भाषणम् आगच्छति मुखद्वयमस्ति यथा नाणकस्य मुखद्वयमस्ति एव भाषायामपि किम् अस्ति सारण्यमपि अस्ति काठिन्यमपि अस्ति कवयः पण्डिताः काठिन्यं मुखं प्रदर्शयन्ति संस्कृतवारि सारण्यं मुखं प्रदर्शयन्ति अतः प्रथमं यद्
यदि सरलता यदि विश्वास भवति तदा एव वयम् अग्रे गच्छामः यदि कठिनम् इति वदामः पृष्ठतः गच्छामः यत् पूर्वं संस्कृतभारत्याः आरम्भात् पूर्वं पण्डिताः सर्वं किं प्रदर्शितवन्तः काठिन्यं नाम शास्त्रीयभाषां प्रदर्शितवन्तः किन्तु तत् दृष्ट्वा जनाः भीताः अतः भाय भयं बिभेति तस्य निश्चिके भाययति किन्तु वयं किं कुर्मः प्रथमं भयं मास्तु वयम् अभयं दद्मः आगच्छतु इति प्रथमम् आहूय अनन्तरं मन्दं मन्दं कृते यदा माता औषधं ददाति कथं करोति मधुरं किमपि किञ्चित् लेपनं कृत्वा ददाति किल अनन्तरं किन्तु तस्य औषधस्य किं फलं भवति ज्वरनिवारणं भवति अतः वयं किं कुर्मः मधुरम् इति उक्त्वा औषधम् अन्तः अनन्तरं किं भवति तस्य क्रिया गच्छति तदा तत्र किञ्चित् कुत्रापि कष्टं नास्ति इति अस्ति वा कुत्र अस्ति सर्वत्र इदानीं सैकल् चालनं करोति आरम्भे एव आगच्छति वा न किञ्चित् अभ्यासेन सरलं भवति एवमेव भाषा अपि अतः यद्यपि कठिनम् इति अस्ति कठिनस्य छेदः कदा भवति इति चेत् अभ्यास अतः एव भगवद्गीताशिबिरं वयं चालयामः कारणं गीतायाम् आचार्यस्य गीताचार्यस्य उपदेशः अस्ति सर्वं कदा साध्यं भवति अभ्यासेन वैराग्येन च द्वयम् उक्तवान् अस्ति अतः वयं सर्वे वैराग्यशालिनः संस्कृतं निश्चयेन पठामि इति अस्माकं मनसि वैराग्यमस्ति संस्कृतेन सम्भाषणं करोमि इति वैराग्यमस्ति संस्कृतकार्यं करोमि इति वैराग्यमस्ति अतः वैराग्यं वैराग्यमस्ति पर्याप्तं न तदर्थम् अभ्यासः अभ्यासेन अतः इदानीं व्याकरणं पठनीयम् इति वैराग्यमस्ति किञ्चित् अभ्यासः करणीयः तदा काठिन्यमपि सारणीयम् किञ्चित् अग्रे गतवान् इदानीं विषयं प्रति आगच्छामः एवं नत्वस्य विषये समस्तपदं सामान्यतया समस्तपदे न कुत्रचित् विशेषतया समस्तपदे अपि भवति तदर्थम् उदाहरणद्वयं वयं स्वीकुर्मः रामायणं शूर्पणखः तद् कथं संज्ञायां नकारस्य नत्वं यत् स्मरामः कुत्र न भवति पदान्ते पदान्तस्य नकारस्य नाम इन् इति यदा अन्तिमे भवति पदस्य अन्ते भवति तत्र परिवर्तनं नास्ति इदानीम् अग्रिमः विषयः अस्ति अत्र संशयः अस्ति वा अस्तु यदि संशयः अस्ति अग्रिमे प्रष्टुं शक्नोति इदानीं प्रयोगः इति वदामः कर्तरिप्रयोगः कर्मणि प्रयोगः भावे प्रयोगः इत्यादिकं वयं पठितवन्तः तत्र सम्भाषणदृष्ट्या यदा वयं पश्यामः सामान्यतया वयं यदा सम्भाषणं कुर्मः अस्माकं सम्भाषणप्रयोगे मातृभाषायाः प्रभावः अथवा परिचितभाषायाः प्रभावः भवत्येव अतः मातृभाषाप्रयोगः अनन्तरं संस्कृतप्रयोगः किञ्चित् परिशीलनं कुर्मः कुत्र भेदः अस्ति इति ज्ञात्वा संस्कृतप्रयोगः चेत् एवं करणीयम् इति अवगच्छामः अस्माकं सम्भाषणे दोषः न सम्भवति एकम् उदाहरणं वदामि तमिळ्भाषायां मरत्तिल् एरुगिरान् इति वदामः मरत्तिल् इति सप्तमी विभक्ति अतः वृक्षे आरोहति इति अनुवादं सामान्यमेवमेव वदामः किल वृक्षे आरोहति इति किन्तु यदा आरोहति इति वदति तत्र द्वितीया रथम् आरोहति वृक्षम् आरोहति केन कारणेन सप्तमी कुर्मः परिचिता भाषा अस्ति मातृभाषा तत्र वयं प्रयोगं कुर्मः तदनुसृत्य वयम् अत्र प्रयोगं कुर्मः अतः
ಮಾತೃಭಾಷಾ ಅಥವಾ ಪರಿಚಿತ ಭಾಷಾ ಪ್ರಯೋಗ ಪ್ರಯೋಗಂ ಅವಲಂಬ್ಯ ಸಂಸ್ಕೃತ ಅನುವಾದ ಏನ್ ಕುರ್ಮ ಸಂಸ್ಕೃತ ಭಾಷಾ ಪ್ರಯೋಗಂ ಕುರ್ಮ ಕುತ್ರಚಿತ್ ಸಾಧುತ್ವ ಭವತಿ ಕುತ್ರಚಿತ್ ಅಸಾಧುತ್ವಿ ಭವತಿ ಅತಃ ವಿಶಿಷ್ಯ ಅನೀಯರ್ ತವ್ಯ ತವ್ಯತ್ ಅನೀಯರ್ ಇತಿ ಪ್ರತ್ಯಯ ದ್ವಯಮಸ್ತಿ ಕಿಲ ತತ್ರ ವಯಂ ಮಾತೃಭಾಷಾ ಪ್ರವೇಣ ಪ್ರಭಾವೇಣ ಪ್ರಯೋಗಂ ಕುರ್ಮ ಅಹಂ ಸಂಸ್ಕೃತಂ ಪಠನೀಯ ಇದು ವದ ನ ಪಠಿಕನೋ ಅಗ್ರಹೇನೋ ವದ ಕಾರಣ ಕಿಂ ನಾನ್ ಇತಿ ಅಸ್ತಿ ತತ್ರ ಜಡಿತಿ ವಯಂ ಕಿಂ ಕುರ್ಮ ಅಹಂ ತಣೀಯರ್ ರೂಪ ತತ್ರ ರೂಪೆ ಭೇದ ನಾಸ್ತಿ ಕಿಂತು ವಾಕ್ಯೇ ವಾಕ್ಯ ರಚನಾಯ ಮಾತೃಭಾಷಾ ಪ್ರಭಾವ ಇಂಗ್ಲಿಷ್ ಮಧ್ಯೆ ಅಪಿ ಐ ಮಸ್ಟ್ ರೀಡ್ ಮಸ್ಟ್ ಐ ಇದೆ ಅಸ್ತಿ ಅತಃ ಅಹಂ ಇದೆ ಆಗತ್ತೆ ಕಿಂತು ತವ್ಯತ್ ಪ್ರಯೋಗಂ ಅನೀಯರ್ ಪ್ರಯೋಗಂ ಪಶ್ಯಾಮಃ ತತ್ರ ಕರ್ಮಣಿ ಪ್ರಯೋಗ ವಾಕ್ಯಂ ಯಥಾ ಭವತಿ ತಥಾ ಭವತಿ ಅತಃ ಮಯಾ ಪಠನೀಯಂ ಇತಿ ತತ್ರ ತೃತೀಯಾ ಭವತಿ ತತ್ರ ಪ್ರಥಮ ಭವತಿ ಅತಃ ಇತಃ ಪರಂ ಯದಾ ವಯಂ ತತ್ ಪ್ರಯೋಗಂ ಕುರ್ಮಃ ತವ್ಯತ್ ಅಥವಾ ಅನೀಯರ್ ಪ್ರಯೋಗಂ ಕುರ್ಮಃ ತತ್ ಸಮ್ಯಕ್ ಸ್ಮರಾಮಃ ತತ್ರ ಏಕಂ ಅಂಶಂ ವಕ್ತುಂ ಇಚ್ಛಾಮಿ ಯದಾ ಅನೀಯರ್ ನಾಮ ಅನೀಯ ತತ್ರ ಪುಲ್ಲಿಂಗಂ ಚೇತ್ ಅನೀಯ ಅನೀಯ ಸ್ತ್ರೀಲಿಂಗೇ ಅನೀಯ ಅನಂತರಂ ಅನೀಯಂ ಇತಿ ಕಾರಣಂ ತ್ರಿಷು ಲಿಂಗೇಷು ಅಪಿ ತಸ್ಯ ರೂಪಂ ಭವತ್ಯೇವ ಅನಂತರಂ ತವ್ಯ ನಾಮ ತವ್ಯ ತವ್ಯ ಇತಿ ಅನೀಯರ ಮಧ್ಯೆ ಕ್ಲೇಶಃ ನಾಸ್ತಿ ಕಿಂತು ತವ್ಯ ಮಧ್ಯೆ ಏವ ಕಿಂಚಿತ್ ಕ್ಲೇಶಃ ಅಸ್ತಿ ಇದಾನಿಂ ಸ್ಥಾತವ್ಯಂ ತಿಷ್ಠತಿ ಅಸ್ತಿ ಸ್ಥಾತವ್ಯಂ ಪಿಬತಿ ಪಾತವ್ಯಂ ಉಷ್ಣಕಾಲೇ ವಯಂ ವದಾಮಃ ಅಧಿಕಂ ಜಲಂ ಪಿಬತು ಜಲಂ ಪಾತವ್ಯಂ ಪಾತವ್ಯಂ ಪಿಬತಿ ಪಾತವ್ಯಂ ತಿಷ್ಠತಿ ಪಠತಿ ಪಠತಿ ಪಠಿತವ್ಯಂ ಅದರ ಈ ಆಗಚ್ಚತಿ ಸ್ಥಿತವ್ಯಂ ಇದು ನಾವು ಉಕ್ತವಂತ ಕಿಲ ತತ್ರ ಏಕತ್ರ ಪಠ್ ಇದೆ ಅಸ್ತಿ ಪಠಿತವ್ಯಂ ತವ್ಯ ತತ್ರ ಕಿಂತು ತತ್ರ ಪೂರ್ವಂ ಅಸ್ತಿ ಈ ಈಕಾರ ಅಸ್ತಿ ಕಸ್ಯ ವ್ಯಾಪಾನಿನಿ ವದತಿ ಇಟ್ ಇತಿ ಆಗಮ ಅಸ್ತಿ ಆಗಮ ಸಂಧಿ ಮಧ್ಯೆ ವಯಂ ಪಠಿತವಂತಃ ಆದೇಶ ಅನಂತರಂ ಆಗಮ ಸಾಮಾನ್ಯ ಸ್ಮರಣಾರ್ಥಂ ವದಂತಿ ಶತ್ರುವತ್ ಆದೇಶ ಮಿತ್ರವತ್ ಆಗಮ ಇತಿ ವದಂತಿ ನಮ್ಮ ಶತ್ರುವತ್ ನಮ್ಮ ಯದಾ ಏಕ ಏಕ ಮಹಾರಾಜ ಅನ್ಯ ರಾಜ್ಯಸ್ಯ ಆಕ್ರಮಣಂ ಕರೋತಿ ಜಯಂ ಪ್ರಾಪ್ನೋತಿ ಸಹ ತಸ್ಯ ಮಹಾರಾಜಸ್ಯ ಸಿಂಹಾಸನೆ ಸಹ ಉಪವಿಶ ಏಕಂ ನಿಷ್ಕಾಸ್ಯ ತತ್ರ ಏವಮೇವ ಆದೇಶ ಇದೆ ಭವತಿ ಏಕಸ್ಮಿನ್ ಅಕ್ಷರೇ ಏಕಸ್ಮಿನ್ ಸ್ಥಾನೆ ಯತ್ ಅಕ್ಷರಂ ಅಸ್ತಿ ತತ್ ನಿಷ್ಕಾಸ್ಯ ಅನ್ಯ ಅಕ್ಷರಂ ಆಗಚ್ಛತಿ ಆದೇಶ ಇದೆ ಇದಾನೀಂ ಯದಾ ರಾಮಃ ವನವಾಸಂ ಕರೋತಿ ಏಕಂ ಏಕಂ ಪಶ್ಯತಿ ಗುಹಂ ಪಶ್ಯತಿ ತದಾ ಓ ಮಮ ಪೂರ್ವಮೇವ ಸಹೋದರಃ ಸಂತಿ ಇದಿ ಏಕಂ ಸಹೋದರಂ ತ್ಯಕ್ತ್ವಾ ಗುಹಂ ಸಹೋದರತ್ವೇನ ಅಂಗೀಕೃತವಾನ್ ವಾ ನ ಮಮ ಪಂಚಮಿತ್ರಾಣಿ ಸಂತಿ ಯಥಾ ಏಕಃ ನೂತನಃ ಆಗಚ್ಛತಿ ಚೇತ್ ಓ ಏಕಂ ನಿಷ್ಕಾಸ್ಯ ಅಹಂ ಭವಂತಂ ಯೋಜಯಾಮಿ ಇದಿ ವದತಿ ವಾ ನ ಯಥಾ ಮಿತ್ರಂ ಚೇತ್ ಪಂಚ ಷಡ್ ನಾಲ್ವರುಡು ಐವರಾನು ಇದಿ ರಾಮಾಯಣೆ ವದನ ಅತಃ
ಆಗಮಃ ನಾಮ ನಿಷ್ಕಾಸನಂನ ಪುನಃ ಯೋಜನೆ ಅತ್ರ ಇಕಾರಸ್ಯ ಇಟ್ ನಾಮ ಇಕಾರಃ ಯಥಾ ತತ್ರ ಧಾತು ರೂಪ ನಂದಿನಿ ಇದೆ ಪುಸ್ತಕಮಸ್ತಿ ತತ್ರ ಪಶ್ಯಂತಿ ಚೇತ್ ಧಾತು ಬೋಧಿ ತಸ್ಯ ಸಮೀಪೆ ಕನಿಚನ ಪದಾನಿ ಭವಂತಿ ಪರಸ್ಮೈ ಪದಂ ಆತ್ಮನೇ ಪದಂ ತಾದೃಶ್ಯಂ ಭವತಿ ಉಭಯ ಪದಂ ಇತ್ಯಾದಿ ಭವತಿ ತತ್ರ ಸೇಠ್ ಅನಿಟ್ ಇದು ಏಕಂ ಭವತಿ ಸೇಠ್ ಅಂದ್ರೆ ಸೌಕಾರ್ಪೇಟ್ ಸೇಠ್ ತತ್ ಇಟ್ ಸಹಿತಂ ಅಸ್ತಿ ಸೇಠ್ ಸ ಇಟ್ ತತ್ರ ಸಂಧಿ ಕಾರಣೇನ ಸೇಟ್ ಇದೆ ನಾಮ ಇಟ್ ಸಹಿತ ಅಸ್ತಿ ಇತ್ಯರ್ಥ ತತ್ರ ಇಟ್ ಆಗಚ್ಚದಿ ಐಡಾಗಮ ಸಾಧ್ಯ ನ ಇಟ್ ಅನಿಟ್ ಇದು ವದ ಸೇಟ್ ಅನಿಟ್ ಇದು ದ್ವಯಂ ಭವ ಸೇಟ್ ಅನಿಟ್ ಇದು ಭವ ನ ಇಟ್ ಅನಿಟ್ ತತ್ರ ತತ್ರಾಪಿ ಸಮಾಸೆ ಆಗತ್ತದೆ ಸೇಟ್ ಅನಿಟ್ ಇದೆ ಸಮಸ್ತ ಪದಮಸ್ತಿ ಅನಿಟ್ ನೈ ತತ್ಪುರುಷಂ ಸರ್ವಂ ಪಠಾಮಃ ಕಿಲ ನ ಧರ್ಮಃ ಧರ್ಮಃ ಅಜಮ ಆಗತ್ತದೆ ಕಿಲ ತತ್ರ ನ ಇಟ್ ಪಶ್ಯತು ನ ಇಟ್ ಕಿಲ ನಾಟ್ ನೇಟ್ ನಾಸ್ತಿ ನೇಟ್ ಇದೆ ವಕ್ತುಂ ಶಕ್ನುಮಃ ತತ್ರ ಸಮಾಸಃ ನಾಸ್ತಿ ಸಂಧಿ ಸಂಧಿ ಭವತಿ ಕಿಂತು ಅನಿಟ್ ಇದು ವದತಿ ತತ್ರ ಸಮಸ್ತ ಪದ ತತ್ರ ಸಮಾಸ ವೇದಾ ಕುರ್ಮಃ ತತ್ರ ಕಿಂ ಭವತಿ ನಕಾರಸ್ಯ ಲೋಪಃ ಭವತಿ ಅಕಾರಃ ಭವತಿ ಅನಂತರಂ ಯದಿ ನಕಾರ ಅನಂತರಂ ಅಚ್ ಭವತಿ ತದಾ ನುಡಾಗಮಃ ಆಗಚ್ಚತಿ ನುಡಾಗಮಃ ನಾಮ ಇನ್ ಆಗಚ್ಚತಿ ಇನ್ ಅತಃ ಅ ಇನ್ ಇಟ್ ಅನಿಟ್ ಇದು ಆಗಚ್ಚತಿ ಅತಃ ತತ್ರ ಧಾತೋಃ ವಿವರಣಂ ಯದಾ ಕರೋತಿ ಆತ್ಮನೇಪದಂ ವಾ ಪರಸ್ಮೈಪದಂ ವಾ ಇದು ಏಕಂ ಭವತಿ ಸೇಟ್ ವಾ ಅನಿಟ್ ವಾ ಇದು ಭವತಿ ಅತಃ ಕುತ್ರಚಿತ್ ವಯಂ ಸ್ಥಾತವ್ಯಂ ಇದು ವದಾಮಃ ಕಿಂತು ಕುತ್ರಚಿತ್ ಕಿಂ ವದಾಮಃ ಪಠಿತವ್ಯಂ ಇಕಾರಃ ಧಾತು ಸಮೀಪೆ ಸೇಟ್ ಇದು ಲಿಖಿತಮಸ್ತಿ ಚೇತ್ ತತ್ರ ಇಕಾರಃ ಭವತಿ ಸೇಟ್ ಚೇತ್ ನೋ ನೋ ಚೇತ್ ಕಿಂ ಭವತಿ ತತ್ರ ಅನಿಟ್ ಅನಿಟ್ ಚೇತ್ ಇಕಾರಃ ನ ಭವತಿ ತದೇವ ನೀ ನೀ ನೇ ನೇಯಿತವ್ಯಂ ಇದು ನಾಸ್ತಿ ಕಿಲ ಲಿಖತಿ ಲೇಖಿತವ್ಯಂ ಲೇಖಿ ಅಸ್ತಿ ಕಿಲ ಲೇಖಿತವ್ಯಂ ಇದು ಅಸ್ತಿ ಈ ಆಗಚ್ಚತಿ ಪಟ್ ಪಠಿತವ್ಯಂ ಇದು ಆಗಚ್ಚತಿ ನಿಮ್ಮ ದಶಮ ಗ್ರಂಥ ಧಾತೂನಾಂ ವಿಷಯ ಪಶ್ಯತು ಗಣಯತಿ ಇದು ವದಾಮಃ ಕಿಲ ಗಣಿತವ್ಯಂ ವಾ ಗಣಯಿತವ್ಯಂ ಗಣಯಿತವ್ಯಂ ತತ್ರ ಗಣಯಿ ಇದು ಭವತಿ ಅನಂತರಂ ಇಟ್ ಆಗಚ್ಚತಿ ಅತಃ ಗಣಯಿತವ್ಯಂ ಧರತಿ ಮೋದೆ ತದಪಿ ಚಿರಾದಿ ಗಣೇವ ಧರತಿ ಧಾರಯತಿ ದ್ವಯಮಪಿ ಅಸ್ತಿ ಧರತಿ ಧರತಿ ಧಾರಯತಿ ಇದು ನಿಜಂಗಮಪಿ ಅಸ್ತಿ ಧಾರಯತಿ ಇದು ದಶಮಗಣೇಪಿ ನಯತಿ ಅಪಿ ಚತುರ್ಥಗಣಿ ಅತಃ ಕಮರ್ಥಂ ಏಕತ್ರ ಇಟ್ಟು ಆಗಚ್ಚತಿ ಕುಮರ್ಥಂ ಯತ್ರ ಏಕತ್ರ ಇಕಾರಃ ನಾಗಚ್ಚತಿ ಪಠಿತವ್ಯಂ ಇತಿ ಅಸ್ತಿ ಕಿಂತು ಸ್ಥಾತವ್ಯಂ ಇತಿ ಅಸ್ತಿ ಕಮರ್ಥಂ ತತ್ರ ಇಕಾರಃ ಆಗಚ್ಚತಿ ಇಟ್ ಆಗಮಃ ಆಗಚ್ಚತಿ ತದು ಧಾತೋಃ ಸ್ವಭಾವಃ ತಸ್ಯ ಸ್ವರೂಪಮಸ್ತಿ ಯದಿ ಸೇಟ್ ಅಸ್ತಿ ತತ್ರ ತವ್ಯತ್ ಪ್ರಯೋಗೇ ಇಕಾರಃ ಭವತಿ ಯತ್ರ ಅನಿಟ್ ಅಸ್ತಿ ತತ್ರ ಇಕಾರಃ ನ ಭವತಿ ತದು ಸ್ಮರಾಮಃ ಅನ್ಯ ರೂಪಾಣಿ ತದರ್ಥಂ ಏಕ ಉತ್ತಮ ಅಸ್ತಿ
प्रयोगपुस्तकः इति एक उत्तम पुस्तकम् अस्ति तत्र एतादृश विषयेषु अधिक अभ्यासान् दत्तवन्तः अतः अभ्यासेन एव कौन्तेय अस्माकं कुशलत्वं कदा भवति अभ्यासेन अतः अत्र उत्तरमपि अस्ति अतः सावधानं वयं पठामः चेत् प्रयोगविस्तरः इति इदानीम् अग्रिमविषयः अस्ति गतवर्गे वयं सकर्मक अकर्मक द्विकर्मक इति पदानां परिचयं प्राप्तवन्तः सकर्मकधातुः नाम यस्य धातोः प्रयोगे कर्मपदं साध्यं भवति सः धातुः सकर्मकधातुः यस्य धातोः प्रयोगे कर्मपदं साध्यं नास्ति तस्य धातोः नाम अकर्मकधातुः कुत्रचित् कर्मद्वयं साध्यं भवति कर्मद्वयं साध्यं भवति अतः द्विकर्मकधातुः द्विकर्मकधातुः तदेव अहम् अत्र लिखितवान् अस्मि द्विकर्मकधातूनाम् एक आवलिः अस्ति अत्र द्विकर्मकधातूनाम् आवलिः दुख याच पच दंड रुधि प्रचि चि ब्रु शासु जिगमत नुषा कर्मयुक् स्यात् अखदितम् तथा स्यात् नीकृ कृष्मः दुख याच पच दंड रुधि प्रच्छि चि ब्रु शासु जि मत् नुषा कर्मयुक् स्यात् अखदितम् तथा स्यात् सन्धिकारेण स्यान् इति तथा स्यान् नीघ्र कृष्वः एते धातवः द्विकर्मकधातवः तत्र किल धातुः नास्ति दुः याच् पच् दण् रुधि प्रच्छि चि ब्रु शासु जि मथ् मुषाम् कर्मयुक् स्यात् अखदितम् तथा स्यात् नी हृ कृष् वहा एते धातवः द्विकर्मकधातवः अर्थः वाक्ये कर्मद्वयं साध्यं भवति तत्र एक सूत्रम् उक्तवान् अस्ति अकथितञ्च अकथितञ्च इति एक सूत्रम् अकथितञ्च इति सूत्रस्य अर्थः इदानीं फलं पतति वृक्षात् फलं पतति इति वदामः वृक्षात् फलं पतति इदानीम् अस्माकम् अपेक्षा अस्ति वयं वक्तुमिच्छामः कस्मात् पतति तस्य नाम विवक्षा इति वक्तुम् इच्छा विवक्षा कस्मात् फलं पतति इति वक्तुम् अस्माकं विवक्षा अस्ति तदा विवक्षानुसारं कारकस्य प्रयोगं कुर्मः विवक्षानुसारं वयं कारकस्य प्रयोगं कुर्मः तत्र
ಅವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಯತ್ರ ಭವತಿ ತತ್ರ ದ್ವಿತೀಯ ಇತ್ಯರ್ಥ. ಯದಿ ಕಾರಕಸ್ಯ ವಿವಕ್ಷ ಅಸ್ತಿ ತರ್ಹಿ ಅರ್ಥಾನುಸಾರಂ ಕಾರಕಸ್ಯ ವಿಭಕ್ತಿ ಪ್ರಯೋಗ ಭವತಿ. ಯತ್ರ ಅಸ್ಮಾಕಂ ವಿವಕ್ಷ ನಾಸ್ತಿ ತರ್ಹಿ ತತ್ರ ದ್ವಿತೀಯ. ಯದಿ ವಿವಕ್ಷ ಅಸ್ತಿ ತತ್ರ ಇದಾನಿಂ ವೃಕ್ಷಾದಿತಿ ಪಂಚಮೀ ವಿಭಕ್ತಿ. ಗೋಪಾಲ ಗಾಂ ದೋಗ್ಧಿ ಇದು ವದ. ಗೋಪಾಲ ಗಾಂ ದೋಗ್ಧಿ ಗಾಂ ದೋಗ್ಧಿ. ಇದಾನಿಂ ಗೋಪಾಲ ಏವ ಕರ್ತ ಅಸ್ತಿ. ಗಾಂ ದುಗ್ಧಂ ಗೋಪಾಲಃ ಗಾಂ ದುಗ್ಧಂ ದೋಕ್ತಿ. ಇದಾನಿಂ ಅತ್ರ ಗೋಪಾಲಃ ದುಗ್ಧಂ ದೋಕ್ತಿ ಕ್ಷೀರಂ ದೋಕ್ತಿ. ತತ್ರ ಕ್ಷೀರಂ ಅಥವಾ ದುಗ್ಧಂ ಕಿಂ ಮುಖ್ಯಮಸ್ತಿ. ಕಾರಣ ಪ್ರಧಾನಂ ಕಾರ್ಯಂ ಕಿಂ ಕರೋತಿ ಸಹ ಕ್ಷೀರಮೇವ ದೋಹನಕ್ರಿಯಾಂ ಕರೋತಿ. ಅತಃ ದುಗ್ಧಂ ಇತಿ ಕರ್ಮಪದಮಸ್ತಿ ತದ್ ಮುಖ್ಯಂ ಕರ್ಮ ಇದೆ. ಪ್ರಧಾನಂ ಕರ್ಮ ಇದಾನಿ ಗಾಂ ಇತಿ ಅಸ್ತಿ. ಕುತಃ ಸಹ ಕ್ಷೀರಂ ದುಗ್ಧಿ ಗಾಂ ಪಂಚಮೀ ವಿಭಕ್ತಿ ಪ್ರಯೋಗ ಕರಣೀಯ. ಕಿಂತು ಅಸ್ಮಾಕಂ ವಿವಕ್ಷ ನಾಸ್ತಿ ಅತಃ ವಯಂ ಕಿಂ ಕುರ್ಮಃ ತತ್ರ ದ್ವಿತೀಯ. ಅವಿವಕ್ಷಿತಂ ಯದಾ ಭವತಿ ಯತ್ರ ಅವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಭವತಿ ತತ್ರ ದ್ವಿತೀಯ. ಯದಿ ವಿವಕ್ಷಿತಂ ಭವತಿ ತದನುಸೃತ್ಯ ವಿಭಕ್ತಿ ಪ್ರಯೋಗಃ ಭವತಿ. ಕಿಂತು ಯತ್ರ ಅವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಭವತಿ ತತ್ರ ದ್ವಿತೀಯ. ಅತಃ ಇವ ಕ್ರಿಯಾ ಕರ್ಮ ಪದಂ ದ್ವಯಂ ಇತಿ ವದ. ಮುಖ್ಯಂ ಕರ್ಮ ಅನಂತರಂ ಗೌಣ ಕರ್ಮ. ಮುಖ್ಯಂ ಮುಖ್ಯಂ ಕರ್ಮ ಅನಂತರ ಗೌಣಂ ಕರ್ಮ. ಸರಳತೆಯಲ್ಲಿ ಏಕಂ ತು ಪ್ರಧಾನಂ ಕರ್ಮ ಅಸ್ತಿ ಪ್ರಧಾನ ಕರ್ಮ ಅಸ್ತಿ ಅನಂತರ ಅಪ್ರಧಾನ ಅಸ್ತಿ. ಕಸ್ಯ ಅಪ್ರಾಧಾನ್ಯಂ ಭವತಿ ಅವಿವಕ್ಷಿತಂ ಅಸ್ತಿ ತತ್ರ ಅಪ್ರಧಾನಂ ಭವತಿ. ಅತಃ ದ್ವಿತೀಯ ವಿಭಕ್ತಿ ಅಕಥಿತಂಚ ಇತಿ ಸೂತ್ರೇಣ ಯದಾ ಆಗಚ್ಚತಿ ತತ್ರ ಯತ್ ಕರ್ಮಪದಮಸ್ತಿ ತದ್ ಗೌಣಂ ಕರ್ಮ ಇದು ಅವಗಚ್ಚಾಮಃ. ಅತಃ ಅನ್ಯತ್ ಇದಾನಿಂ ದುಗ್ಧಂ ಏವ ಪ್ರಧಾನಮಸ್ತಿ ಅತಃ ತತ್ರ ನಿಶ್ಚಯೇನ ದ್ವಿತೀಯ ಏವ ಅನ್ಯತ್ ನಾಸ್ತಿ. ಕಿಂತು ಕಸ್ಮಾತ್ ದುಗ್ಧಿ ಇದು ಯದಃ ಪ್ರಶ್ನಃ ಭವತಿ ತತ್ರ ಕಸ್ಮಾತ್ ಇದಿ ಯದಾ ಪ್ರಶ್ನಃ ಭವತಿ ಸಾಮಾನ್ಯ ಪಂಚಮೀ ವಿಭಕ್ತಿ ಕುರ್ಮಃ. ಕಿಂತು ಅತ್ರ ದ್ವಿತೀಯ ಆಗಚ್ಚತಿ ಕಾರಣ ಕಸ್ಮಾತ್ ಇದಿ ವಿವಕ್ಷಿತಂ ನಾಸ್ತಿ ಅವಿವಕ್ಷಿತಂ ಇದಿ ವದ. ಅವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಯತ್ರ ಭವತಿ ಅವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಯತ್ರ ಭವತಿ ತತ್ರ ದ್ವಿತೀಯ. ಅತಃ ಏವ ದ್ವಿಕರ್ಮಕ ರೂಪೇಣ ವಾಕ್ಯಾನಿ ಆಗಚ್ಚಂತಿ. ಕಿಂತು ಧಾತೂನ ವಿಶೇಷ ಕಾರಣ ಸರ್ವತ್ರ ಇದಿನ ಅತಃ ಇವ ಸಹ ಅದಕ್ಕೆ ಲಿಸ್ಟ್ ದತ್ತವಾನ್. ಏತೇಷಾಂ ಧಾತೂನಾಂ ಏತೇಷಾಂ ಧಾತೂನಾಂ ಪ್ರಯೋಗೇ ಯದಾ ಅವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಭವತಿ ತತ್ರ ದ್ವಿತೀಯ ಭವತಿ. ವಿವಕ್ಷಿತಂ ಕಾರಕಂ ಇದೆ ಚೇತ್
अर्थानुसारं विभक्तिः भवति किन्तु यदा अविवक्षितं भवति तत्र द्वितीया भवति अतः एव द्विकर्मकधातवः इति एकः निश्चितसंबन्धः एतेषां लोके इत्यर्थः एतेषां प्रयोगे एतस्य प्रयोगः यदा प्रयोगं पश्यामः कर्तरीकर्मणि वाक्यमाद आगच्छति कर्तरीवाक्ये अस्माकं क्लेशः न भवति यदा कर्मणि वाक्यपरिवर्तनं कुर्मः तत्रैव क्लेशः भवति तत्रैव क्लेशः भवति अतः इदानीं कर्मपदद्वयमस्ति सामान्यं यदा कर्तरीतः कर्मणि प्रयोगं कुर्मः कर्मणि वाक्ये कर्तरीवाक्ये यत् पदं द्वितीयायाम् अस्ति तत्पदं कर्मणि वाक्ये प्रथमायां भवति बालकः पाठं पठति पाठमिति पाठः इति कर्मणि आगच्छति अतः एकक्रिया तद् कर्मपदमस्ति चेत् सन्देहः नास्ति कर्मणि पदं तद् कर्मपदं नास्ति एव इति चेत् इतोपि सन्तोषः किल किन्तु कर्मपदद्वयम् अस्ति चेत् किं कुर्मः द्वयमपि एतद् भवति वा कर्मपदं भवति वा अथवा कर्तृपदं प्रथमायां भवति वा इति संशयः भवति अत्र मुख्यं कर्म यदस्ति तत् प्रथमायां भवति मुख्यं कर्म यदस्ति तत् प्रथमायां भवति गौणकर्म द्वितीयायाम् एव गौणकर्म द्वितीयायाम् एव भवति द्वितीयायामेव भवति अतः यदा प्रयोगपरिवर्तनं कुर्मः द्विकर्मकधातवः यदा आगच्छन्ति तदा गौणकर्म अथवा गौणं कर्म वा अथवा मुख्यं कर्म वा इति दृष्ट्वा यत् पदं मुख्यकर्म अस्ति मुख्यं कर्म अस्ति तत्पदस्य किं भवति प्रथमायुधवाक्यं भवति गौणकर्मस्य एवमेव भवति तत् स्मरामः तत् वयं स्मरामः इदानीम् एकम् उदाहरणं सरलम् उदाहरणं स्वीकुर्मः दुग्धं नपुंसकलिङ्गम् अतः प्रथमा वा द्वितीया वा संशयः इदानीं आचार्यः शिष्यं प्रश्नं पृच्छति पृच्छति पृच्छदातु अस्ति इदानीम् आचार्यः पृच्छति किल अत्र आचार्यः कर्ता अस्ति अत्र संशयः नास्ति किन्तु शिष्यम् इति एकमस्ति प्रश्नम् इति अस्ति अत्र मुख्यं कर्म किम् अनन्तरं गौणकर्म किम् चिन्तयतु अत्र पृथक् वाक्यं यदा स्वीकुर्मः आचार्यः शिष्यं पृच्छति आचार्यः प्रश्नं पृच्छति अत्र संशयः किल इदानीम् अत्र शिष्यं यदा पृच्छति इति वदामः शिष्यः प्रधानः वा प्रश्नः प्रश्नशब्दः प्रधानः वा प्रश्नं पृच्छति प्रश्नशब्दः एव मुख्यकर्म इदानीं चिन्तयतु मार्गं पृच्छति
मार्गः कः इति पृच्छति कस्मात् पृच्छति छात्रात् पृच्छति अथवा छात्राय इति वदामः तत्र अन्यविभक्ति इदानीं प्रश्नं पृच्छति इति अस्ति किल तत्र अन्यविभक्ति रूपस्य साध्यता अस्ति वा अन्यविभक्तिप्रयोगं कर्तुम् इदानीं शिष्याय शिष्ये पृच्छति किल अन्यविभक्तिरूपं यत्र साध्यमस्ति तद् गौणकर्म गौणकर्म भवति किन्तु अन्य पदस्य विभक्तिप्रयोगं कर्तुं तत्र साध्यं नास्ति तत्र मुख्यकर्म इति अतः पृच्छति तस्य पृच्छति तस्य कर्मणि पृच्छते कर्मणि प्रयोगे सर्वथा क्रियापदम् आत्मनेपदे एव भवति नियमः अस्ति पृच्छते केन पृच्छते आचार्येण पृच्छते अनन्तरं इदानीं केन पृच्छते तत्र आचार्यः आचार्येण इति कृतवन्तः इदानीं कर्मपदस्य प्रथमा विभक्ति शिष्यः इति वा अथवा प्रश्नः इति वा प्रश्नः प्रश्नः आचार्येण पृच्छते शिष्यं पृच्छते द्वितीयायामेव अतः यदा द्विकर्मकधातवः आगच्छन्ति तत्र कर्मद्वयं तस्य स्वरूपं कथं भवति एकं तु मुख्यकर्म भवति अथवा गौणकर्म प्रधानं कर्म अथवा अप्रधानं कर्म इति भवति अप्रधानकर्म यत्र अस्ति तत्र परिवर्तनं न भवति द्वितीया एव भवति प्रधानकर्म इति अस्ति तत्र परिवर्तनं भवति तत्रैव परिवर्तनं एते दातव्य एव बिभति तत्र साध्यमस्ति वा द्विकर्मकस्य हरिः जलं पिबति हरिः क्षीरं पिबति मूत्रात् जलं पिबति एकं तु यदा व्याकरणशास्त्रम् इति पश्यामः प्रथमतया पाणिनी वाक्यानां सृष्टिं न कृतवान् भाषापूर्वम् आसीत् पाणिनेः उद्देशः कः इति चेत् प्रयोगस्य साधुत्वप्रतिष्ठापनं मम उद्देशः यानि पदानि सन्ति गच्छता कालेन जनाः स्व इच्छया प्रयोगं कुर्वन्ति भाषा नष्टा भवति अतः सः किं कृतवान् विद्यमानानां प्रयोगानां संरक्षणं तदर्थमेव तस्य नियमान् योजितवान् अस्ति पाणिनिकालात् अनन्तरं वररुचिसदृशाः तस्मिन् सन्दर्भे इतोपि बहूनि पदानि आगतानि तत्र वार्तिकरूपेण ते योजितवन्तः सन्ति पाणिनिना यदुक्तं पाणिनिकालात् परं यदा इतोपि बहूनि पदानि आगतानि कुत्र योजनीयानि इति भवान् उक्तवान् इदानीं पिबति अस्ति तत्र द्विकर्मकं साध्यं वा इति उक्तवान् कदाचित् एवं प्रयोगः अस्ति तर्हि सः किं करोति तत्र अमेन्मेण्ट् करोति तत्र एवम् एतदपि योजयतु इति तस्य नाम वार्तिकम् अतः
कदाचित् वार्तिके भवितुम् अर्हता अस्ति, तत्सर्वं परिशीलनं। किन्तु पाणिनी किं करोति, द्विकर्णकम् इति वदति, अनन्तरं ते एक लिस्ट् दत्तवन्तः। अतः व्याकरणशास्त्रे प्रथमं ट्राक् मध्ये गच्छामः, अनन्तरं कुत्र डैवर्शन् अस्ति निर्देशानुसारं तत्र, अनन्तरं तत्र वैयाकरणाः भाष्यकाराः ते किं कुर्वन्ति, एवमपि भवति। कारणं बहुविध इदानीं कारकाणि षड् इति वदामः, तत्र अभिप्रायभेदः अस्ति, षष्टिविभक्तेः कारकत्वम् अस्ति इत्यपि केचन वदन्ति, अभिप्रायभेदाः भवन्ति। अतः एवं व्याकरणशास्त्रे, अतः इदानीं किम् अस्माकं स्तरे प्रथमम् एते द्विकर्मकधातवः भवन्ति। यदा कर्मणि प्रयोगं कुर्मः तत्र मुख्यकर्म यदस्ति तस्य प्रथमा भवति, गौणकर्म यदस्ति तद् द्वितीया भवति, तद् स्मरामः। समयः।